सम्भूषन्नध्वनस्तिरभ्यं हो विमुचो नपाः सक्ष्वादेव प्रणस्पुराः यो नः पूषन्नघो वृको दुःसेव आदिदेशतीः अपस्मतं पथो यहिः अपत्यं परिपन्थिनं मुषीवाणं हुरश्चितं दूरमधिश्रुते रजाः त्वन्तस्य द्वया विनोघशंसस्य कस्यचित् पदाभितिष्ठत पुषिम् आतत्तेदस्रमन्दुमा पूषन्नवो वृणीमहे येन पितृन चोदयाः अधानो विश्वसौभगहिरण्यवाशीमत्तमाः धनानि सुषणाकृधीः अतिनः सश्चतो नयसुगानः सुपथा कृणुः पूषन्निह क्रतुं विदाः अभिसूय वसन्नयननवज्वारोः अध्वनेः पूषन्निह क्रतुं विदाः शग्धिकूर्ध्वप्रयंसि च शिशीः प्राः स्युदरम् पूषन्निह क्रतुं विदाः न पूषणं मेधामसि सूक्तैरभिगृणीमसि वसूनि दस्ममीमहे।